भगवान शिव बोले, हे श्रीहरे, आपने मेरे स्वरूप का स्मरण करते हुए शिव सहस्रनाम का पाठ किया है, इसलिए आपके सभी मनोरथों की सिद्धि होगी। मेरे द्वारा दिया गया यह सुदर्शन चक्र तुम्हें सदैव भयमुक्त करता रहेगा। जो भी मनुष्य प्रातःकाल शुद्ध हृदय एवं भक्ति भावना से प्रतिदिन मेरे सहस्त्र नामों का पाठ करेगा अथवा सुनेगा, उसे सभी सिद्धियां प्राप्त हो जाएंगी। उसे किसी प्रकार का दुख या भय नहीं होगा। इस महास्तोत्र का 100 बार पाठ करने से अवश्य कल्याण होता है। सभी प्रकार के रोग नष्ट हो जाते हैं तथा अभीष्ट फल की प्राप्ति होती है। इस प्रकार इस सहस्रनाम स्तोत्र का पाठ करने से मनुष्यों को सभी प्रकार के सुखों की प्राप्ति होती है तथा उसकी सभी मनोकामनाएं अवश्य पूर्ण होती हैं। साथ ही वह जीवन मरण के झंझटों से छूटकर मोक्ष को प्राप्त करता है। तो चलिए शुरू करते हैं शिव सहस्त्र नाम पाठ। शिवः हरः मृडः रुद्रः पुष्करः पुष्पलोचनः अर्थिगम्यः सदाचारः शर्वः शंभुः महेश्वरः चंद्रापीडः चंद्रमौली विश्वं विश्वभ्रेश्वरः वेदांतसार संदोहः कपाली नीललोहितः ध्यानाधारः अपरिच्छेद्यः गौरी भर्ता गणेश्वरः अष्टमूर्तिः विश्वमूर्तिः त्रिवर्ग स्वर्ग साधनः ज्ञानगम्य दृढप्रज्ञः देवदेवः त्रिलोचनः वामदेवः महादेवः पटुः परिवृढः दृढ़ः विश्वरूप विरूपाक्षः वागीशः शुचिसत्तमः सर्वप्रमाण संवादी वृषांकः वृश्वाहनः ईशः पिनाकी खट्वांगी चित्रवेशः चिरंतनः तमोहरः महायोगी गोप्ता ब्रह्मा धूर्जटी कालकालः कृत्तिवासाः सुभगः प्रणवात्मक उत्नग्रह पुरुषः जुष्य दुर्वासाः पुरुषासनः दिव्यायुधः स्कंदगुरुः परमेष्टि परात्परः अनादिमध्यनिधनः गिरीशः गिरिजाधवः कुबेरबन्धुः श्रीकण्ठः लोकवर्णोत्तमः मृदुः समाधिवेद्यः कोदण्डी नीलकंठ परश्वधी विशालाक्षः मृगव्याधः सुरेशः सूर्यतापनः धर्मधाम क्षमाक्षेत्रम भगवान भगनेत्रभित उग्रः पशुपतिः तार्थः प्रियभक्तः परन्तपः दाता दयाकरः दक्षः कपर्दी कामशासनः श्मशाननिलयः सूक्ष्मः श्मशानस्थ महेश्वरः लोककर्ता मृगपतिः महाकर्ता महौषधिः उत्तरः गोप्तियः गोप्ता ज्ञानगम्यः पुरात्नः नीतिः सुनीतिः शुद्धात्मा सोमः सोमृतः सुखी सोमपः अमृतपः सौम्यः महातेजाः महाद्युतिः तेजोमयः अमृतमयः अन्नमयः सुधाप्तिः अजातशत्रुः आलोकः संभाव्यः हव्यवाहनः लोककरः वेदकरः सूत्रकारः सनातनः महर्षिपिलाचार्यः विश्वदीप्तिः त्रिलोचनः पिनाकपाणिः भूदेवः स्वस्तिदः स्वस्तिकृत सुधिः धातृधामा धामकरः सर्वगः सर्वगोचरः ब्रह्मस्क विश्वसृक् सर्गः कर्णिकारप्रियः कविः शाखः विशाखः गोशाखः शिवः भीष्कनुत्तमः गंगाप्लवोदकः भव्यः पुष्कलः स्थप्तिः स्थिरः विजितात्मा विधेयात्मा भूतवाहन सारथिः सगणः गणकायः सुकीर्तिः छिन्न संशयः कामदेवः कामपालः भस्मोद्धूलितविग्रहः भस्मप्रियः भस्मशायी कामी कान्तः कृतागमः समावर्तः अनिवृत्तात्मा धर्मपुञ्ज सदाशिवः अकल्मषः चतुर्बाहु दुरावासः दुरासदः दुर्लभः दुर्गमः दुर्गः सर्वायुधविशारदः अच्यात्मयोगनिलयः सुतन्तु तन्तुवर्धनः शुभांगः लोकसारंगः जगदीशः जनार्दनः भस्मशुद्धिकरः मेरुः ओजस्वी
शुद्ध विग्रह असाध्यः साधुसाध्यः भूत्यमर्कटृपधृक् हिरण्यरेताः पौराणः रिपुजीवहरः बलि महाहृदः महागर्तः सिद्धवृन्दारवन्दितः व्याघ्रचर्माम्बरः व्याली महाभूतः महानिध्यः अमृताशः अमृतवपुः पांचजन्य प्रभंजन पंचविंशतितत्वस्थ पारिजातः परावरः सुलभः सुव्रतः शूरः ब्रह्मवेदनिधिः निधिः वर्णाश्रमगुरुवः वर्णी शत्रुजित् शत्रुतापनः आश्रमः क्षपणः क्षामः ज्ञानवान् अचलेश्वरः प्रमाणभूतः दुग्गेयः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः गुणराश्यः गुणाकरः सत्यः सत्यपरः अदीनः धर्माङ्गः धर्मसाधनः अनन्तदृष्ट्यः आनन्दः दण्डः दम्येता दमः अभिवाद्यः महामाया विश्वकर्म विशारदः वित्रागः विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः जित्कामः अजितप्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजाप्तिः तरस्वी तारकः धीमान् प्रधानः प्रभुः अव्ययः लोकपालः अन्तर्हितात्मा कल्पादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञः अनियमः नियताश्रयः चन्द्रः सूर्यः शनिः केतुः वराङ्गः विद्रुमच्छविः भक्तिवश्यः परब्रह्म मृगबाणार्पण अनघः अद्र्यः अद्रयालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालयः तुष्टः मङ्गल्यः मङ्गलावृतः महात्पाः दीर्घत्पाः स्थविष्ठः स्थविरो ध्रुवः अह संवत्सरः व्याप्तिः प्रमाणं परमतपः संवत्सरकरः मंत्रप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः महारेताः महाबलः योगी योग्यः महातेजाः सिद्ध्यः सर्वादि अग्रः वसुः वसुम्नाथः सत्यः सर्वपापहरोहरः सुकीर्तिशोभनः श्रीमान् वेदांग वेदविन्मुनियः भ्राजिष्णुः भोजन्मः भोक्ता लोकनाथ दुराधरः अमृतः शाश्वतः शान्तः बाणहस्तः प्रतापवान् कमण्डलुधरः धन्वी अवागमनसगोचरः अतीन्द्रियो महामायः सर्वावासः चतुष्पथः कालयोगी महानादः महोत्साहो महाबलः महाबुद्ध्यः महावीर्यः भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतियः अनिर्देशवपुः श्रीमान् सवाचार्यम्नोक्तिः बहुश्रुतः अमहामायः नियतात्मा ध्रुवो ध्रुवः ओजस्तेजोद्युतिधरः जनकः सर्वशासनः नृत्यप्रियः नित्यनृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरः बुधः मन्त्रः समानः सारसम्प्लवः युगादिकृद्युगावर्त गम्भीरः वृषवाहनः इष्ट अविशिष्ट शिष्टेष्टः सुलभः सारशोधनः तीर्थरूपः तीर्थनामा तीर्थदृश्यः तीर्थदः अपानिध्यः अधिष्ठानं दुर्जयः जयकालवितः प्रतिष्ठितः प्रमाणज्ञः हिरण्यक्वचः हरिः विमोचनः सुरगणः विद्वेषः विन्दुसंश्रयः बालरूपः अब्लोन्मत्तः अविकर्ता गहनः गुहः कर्णं कारणं कर्ता सर्वबन्धविमोचनः व्यवसायः व्यवस्थानः स्थानदः जगदादिजः गुरुदः ललितः अभेदः भावात्मात्मनि संस्थितः वीरेश्वर वीरभद्रः वीरासनविधिः विराट वीरचूडामणिः वेत्ता चिदानंद नदीधरः आज्ञाधारः त्रिशूली शिपिविष्टः शिवालयः वालखिल्य महाचापः तिग्मांशुः बधिरः खगः अभिरामः सुशर्णः नः सुब्रह्मण्यः सुधाप्तियः मघवान् कौशिकः गोमान् विरामः सर्वसाधनः ललाटाक्षः विश्वदेह सारः संसार चक्रभूत अमोधदण्डः मध्यस्थः
हिरण्यः ब्रह्मवर्चसी परमार्थः परो मायी शम्बरः व्याघ्रलोचनः रुचिः विर्च्यः स्वबन्धु वाचस्पति अहर्पतिः रविः विरोचनः स्कन्दः शास्ता वैवस्वतो यमः युक्तिरुन्नतकीर्तिः सानुरागः पंगजयः कैलासाधिपतिः कान्तः सविता रविलोचनः विद्वत्तमहवीद्भयः विश्वभर्ता अनिवारितः नित्यः नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवाः विश्वसः ध्येयः दुःस्वप्ननाशनः उत्तारणः दुष्कृतिः विज्ञेयः दुस्सहः अभवः अनादिः भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरः रुचिरागन्ध जननः जनजन्मादिः प्रीतिमान् नीतिमान् ध्रुवः वसिष्ठः कश्यपः भानुः भीमः भीमपराक्रमः प्रणवः सत्पथाचारः महाकोशः महाधनः जन्माधिपः महादेवः सकलागम्पारगः तत्त्वम् तत्त्ववित् एकात्मा विभुः विश्वभूषणः ऋष्यः ब्राह्मणः ऐश्वर्यजन्ममृत्युजरातिघः पञ्चयज्ञस्मुत्पत्तिः विश्वेशः विमलोद्यः आत्मयोनिः अनाद्यन्तः वत्सलः भक्तलोकधृक् गायत्रीवल्लभः प्रांशु विश्वावासः प्रभाकरः शिशुः गिरिर्तः सम्राट् सुषेणः सुरशत्रुः अमोघृष्टनेमिः कुमुदः विगतज्वरः स्वयं ज्योतिस्नुज्योतिः आत्मज्योतिः अचञ्चल पिङ्गलः कपिलश्मश्रुः भालनेत्र त्रयीतनुः ज्ञानस्कन्दो महानीतिः विश्वोत्पत्तिः उपप्लवः भगो विवस्वानादित्यः योगपारः दिवसपतिः कल्याणगुणनामा पापः पुण्यदर्शनः उदारकीर्तिः उद्योगी सद्योगी सत्सन्मयः नक्षत्रमाली नारकेशः स्वाधिष्ठानपदाश्रयः पवित्रपापहारी मणिपूरः नभोक्तिः हौत्पुण्डरीकमासीनः शक्रः शान्तः वृषाक्यः उष्णः गृहपतिः कृष्णः समर्थ अनर्थनाशनः अधर्मशत्रुः अज्ञेयः पुरुहूतः पुरुश्रुतः ब्रहागर्भः बृहद्गर्भः धर्मधेनुः धनागमः जगद्धितैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतर्तः ध्वनिः अरागः नयनाध्यक्षः विश्वामित्रः धनेश्वरः ब्रह्मज्योतिः वसुधामा महाज्योतिर्नुत्तमः मातामहः मातृष्वानभस्वान् नागारधृक् पुलस्त्यः पुलः अगस्त्यः जातुकर्ण्यः पराशरः निरावरणनिर्वारः वैरञ्च्यः विष्टश्रवाः आत्मभुवः अनुरुद्धः अत्र्यः ज्ञानमूर्तिः महायशाखः लोकवीराग्रणीः वीरः चण्डः सत्यपराक्रमः व्यालाकल्पः महाकल्पः कल्पवृक्षः कलाधरः अनुकृष्णुः अचलः रोचिष्णुः विक्रमोन्नतः आयुः शब्दप्तिः वेगी प्लवनः शिखिसार्थिः असंसृष्टः अतिथ्यः शक्रप्रमाथी पादपासनः वसुश्रवाः हव्यवाः प्रतप्तः विश्वभोजनः जप्यः जरादिश्मनः लोहितात्मा तनून्पात् बृहच्छ्व नभोयोनिः सुप्रतीकः तमिस्रः निदाघस्तपनः मेघः स्वक्षः परपुरञ्जय सुखानिलः सुनिष्पन्न सुरभिः शिशिरात्मकः वसन्तो माधवः ग्रीष्मः नभस्यः बीजवाहनः अंगिरा गुरुः आत्रेयः विमलः विश्ववाहनः पावनः सुमतिर्विद्वानः त्रैविद्यः वरवाहनः मनोवृद्धिरहङ्कारः क्षेत्रज्ञः क्षेत्रपालकः जमदग्निः बलनिधिः विगालः विश्वगालवः अघोरः अनुत्तरः यज्ञश्रेष्ठः निःश्रेयस्प्रदः शैलः गगनकुन्दाभः दानवार्यः अरिन्दमः रजनीजनकचारुः निःशल्यः लोकशल्यधृक् चतुर्वेदः चतुर्भावः चतुरश्चतुर्प्रियः आम्नायः समाम्नायः तीर्थदेव शिवालयः बहुरूपः महारूपः
सर्वरूपश्चराचरः न्यायनिर्णायको न्यायी न्यायगम्यः निरञ्जन सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जन मुण्डः विरूपः विक्रान्तः दण्डी दान्तः गुणोत्तमः पिङ्गलाक्षः जनाध्यक्षः नीलग्रीवः निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परञ्ज्योतिः पारम्पर्यफलप्रदः पद्मगर्भः महागर्भः विश्वगर्भः विचक्षणः पराव्रज्ञः वरदः वरेण्यः महास्वनः देवासुरगुरुर्देवः देवासुरन्मस्कृतः देवासुरमहामित्रः देवासुरमहेश्वरः देवासुरेश्वरः दिव्यः देवासुरमहाश्रयः देवदेवमयः अचिन्त्यः देवदेवात्मसंभवः सद्योनियः असुरव्याघ्रः देवसिंह दिवाकरः विबुधाग्रचरश्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखि श्रीपर्वतप्रियः वज्रहस्तः सिद्धखड्गः नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नन्दी नन्दीश्वरः अनन्तः नग्नव्रतधरः शुच्यः लिङ्गाध्यक्षः सुराध्यक्षः योगाध्यक्षः युगावः स्वधर्मा स्वर्गतः स्वर्गस्वरः स्वरमयस्वनः बाणाध्यक्षः बीजकर्ता धर्मवृद्धर्मसंभवः दम्भः अलोभः अर्थविच्छम्भुः सर्वभूतमहेश्वरः श्मशाननिलयः त्र्यक्षः सेतुः अप्रतिमाकृतिः लोकोत्तरस्फुटालोकः त्र्यम्बकः नागभूषणः अन्धकार्यः मुखद्वेषी विष्णुगन्धर्पातनः हीनदोषः अक्षयगुणः दक्षार्यः पूषदन्तभित् धूर्जटी खण्डपरशुः सकलो निष्कलः अनघः अकालः सकलाधारः पाण्डुराभः मृडो नटः पूर्णः पूर्यता पुण्यः सुकुमारः सुलोचनः साम्यप्रियः अक्रूरः पुण्यकीर्तिः अनाम्यः मनोजवः तीर्थकरः जटिलः जीवितेश्वरः जीवितान्तकरः नित्यः वसुरेता वसुप्रदः सद्गतिः संस्कृतिः सिद्धिः सज्जातिः खलकण्टकः कलाधरः महाकालभूतः सत्यप्रायणः लोकलावण्यकर्ता लोकोत्तर सुखालयः चंद्र संजीवन शास्ता लोकगूढ़ः महाधिपः लोकबन्धुलोकनाथः कृतज्ञः कीर्तिभूषणः अनपायोक्षरः कान्तः सर्वशस्त्रभृतावरः तेजोम्योद्युतिधरः लोकानामग्रणीयः अणुः शुचिस्मितः प्रसन्नात्मा दुर्जेयः दुर्तिक्रमः ज्योतिर्मयः जगन्नाथः निराकारः जलेश्वरः तुम्बबीनः महाकोपः विशोकः शोकनाशनः त्रिलोकपः त्रिलोकेशः सर्वशुद्ध्यः अधोक्षज अव्यक्तलक्षणो देवः व्यक्ताव्यक्तः विशाम्पतिः वर्षीलः वसगुणः सारः मान्धनः भयः ब्रह्मा विष्णु प्रजापालः हंसः हंसक्तिः वयः वेथा विधाता धाता स्रष्टा हर्ता चतुर्मुखः कैलासशिखरावासी सर्वावासी सदाक्तिः हिरण्यगर्भः दुहिनः भूतपालः भूप्तिः सद्योगी योगविद्योगी वरदः ब्राह्मणप्रियः देवप्रियो देवनाथः देवज्ञः देवचित्कः विष्माक्षः विशालाक्षः वृषदो वृषवर्धनः निर्ममः निरहङ्कारः निर्मोहः निरुपद्रवः दर्पः दर्पदः दृप्तः सर्वर्तुप्रवर्तकः सहस्रजित् सहस्रार्ची स्निग्ध प्रकृति दक्षिणः भूतभव्यभवन्नाथः प्रभवः भूतिनाशनः अर्थः अनर्थः महाकोशः परकार्यक पंडितः निष्कण्टकः कृतानंद निर्व्याजो व्याजमर्दनः सत्यवान सात्विक सत्यकीर्तिः स्नेहकृतागमः अकम्पितः गुणग्राही नैकात्मा नैकर्मकृत् सुप्रीतः सुमुखः सूक्ष्मः सुकरः दक्षिणानिलः नन्दिस्कन्धधरः धुर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसत्वः गोविन्दः सत्ववाहनः
अधृतः स्वधृतः सिद्धः पूतमूर्तिः यशोधनः वाराहं धृक्शृंगी बलवान एक नायकः श्रुतिप्रकाशः श्रुतिमान एक बंधु अनेककृत श्रीवत्सल शिवारंभः शांतभद्रः समः यशः भूष्यः भूषणः भूतिः भूतकृत भूतभावनः अकंपः भक्तिकायः काल्ः नीललोहितः सत्यव्रतः महात्यागी नित्यशान्तिप्रायणः परार्थवृत्तिर्वरदः विरक्तः विशारदः शुभदः शुभकर्ता शुभनामः शुभः स्वयं अनर्थितः अगुणः साक्षी अकर्ता कनकप्रभा स्वभावभद्रः मध्यस्थः शत्रुघ्नः विघ्ननाशनः शिखण्डी कवची शूली जटी मुंडी च कुंडली अमृत्युः सर्वदृसिंहः तेजोराशिर्महामणिः असंख्ययो प्रमेयात्मा वीर्यवान वीर्यकोविदः वेद्य वियोगात्मा परावर मुनीश्वरः अनुत्तमो दुराधर्षः मधुरप्रियदर्शनः सुरेशः शरणं सर्वः शब्दब्रह्म सतांगतिः कालकालः कंकणीकृत वासुकिः महेश्वासः महीभर्ता निष्कलंक कालपक्षः विशृंखलः द्युम्नस्तरणिः धन्यः सिद्धिदः सिद्धिसाधनः विश्वतः संवृतः स्तुत्यः व्यूढोरस्कः महाभुजः सर्वयोनिः निरातंकः नरनारायण प्रियः निर्लेपो निष्प्रपंचात्मा निव्यंग व्यंगनाशनः स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिः निरंकुशः निर्वद्यम्योपायः विद्याराश्यः रसप्रियः प्रशान्तबुद्धि अक्षुण्णः संग्रही नित्यसुन्दरः वैयाघ्रधुर्यः धात्रीशः शाकल्यः शर्वरीप्तिः परमार्थ गुरुर्दत्तः सूर्यः आश्रितवत्सलः सोमः रसज्ञ रसदः सर्वसत्त्वावलम्बनः